श्रीब्रह्म उवाच। नौमिद्यते भ्रवपुषे तदिदम्बराय गुञ्जावतंश परिपिच्चलसन्मुखाय वन्यस्रजे कवलवेत्रविशानवेणु लक्ष्मश्रिये मृदुपदे पशुपाङ्गजाय। अस्यापि देववपुषो मदनुग्रहस्य स्वेच्छामयस्य न तु भूतमयस्य कोऽपि नेषेमहि त्ववसितं मनसान्तरेण साक्षात्तवैव किमुतात्मसुखानुभूते। ज्ञाने प्रयासमुदपास्य नमन्त एव जीवन्ति सन्मुखरितां भवदीयवार्तां स्थाने स्थिता श्रुतिगतां तनुवान्मनोभिर्ये प्रायसो जितजितोऽप्यसि तैस्त्रिलोक्याम्। श्रेयश्रुतिं भक्तिमुदस्य ते विभो क्लिश्यन्ति ये केवलबोधलब्धये तेषामसौ क्लेशलयेव शिष्यते नान्यद्यथा स्थूलतुषावघातिनाम्। पुरेह भूमन् बहवोऽपि योगिनस्त्वदर्पितेह निजकर्मलब्धय विबुध्य भक्त्यैव कथोपनीतया प्रपेदिरेञ्जच्युत ते गतिं पराम्। तथापि भूमन् महिमा गुणस्य ते विबोधमर्हत्यमलान्तरात्मभिः अविक्रियात् स्वानुभवादरूपतो ह्यनन्यबोध्यात्मतया न चान्यत। गुणात्मनस्तेऽपि गुणान् विमातुं हितावतीर्णस्य क ईशिरेस्य कालेन यैर्वा विमितासु कल्पैर्भूपांसवखे मिहिकाद्युभाष। तत्तेऽनुकम्पां सुसमीक्षमाणो भुञ्जान एवात्मकृतं विपाकं हृद्वाग्वपुर्भिर्विदधन्नमस्ते जीवेत यो मुक्तिपदे सदाय वाक्। पश्येष मे नार्यमनन्तमाद्ये परात्मनि त्वय्यपि मायि मायिनी मायां वितत्येक्षितमात्मवैभवं ह्यहं कियान् ऐच्छम् इवाचिरग्नौ। अत क्षमस्वाच्युत ते रजो भुवो ह्यजानतस्तत्पृथगीशमानिना अजावलेपान्दतमोन्दचक्षुष एषोऽनुकम्प्यो मयि नाथवानिति। क्वाहं तमो महदहं चराग्निवार्भू संवेस्थितान्दगतसप्तवितस्तिकाय क्वेदृग्विधा विगणितान्दपरानुचर्य वाताद्वरोमविवरस्य च ते महित्तम्। उत्क्षेपणं गर्भगतस्य पादयो किं कल्पते मातुरदोक्षजागसे किमस्ति नास्ति व्यपदेशभूषितं तवास्ति कुक्षे कियदप्यनन्त। जगत्त्रयान्तोदधि सम्प्लबोधे नारायणस्योदरनाभिनालात् विनिर्गतो जस्त्विति वान्न वै मृष किन्त्वीश्वरत्वन्न विनिर्गतोऽस्मि। नारायणस्त्वं न हि सर्वदेहिनां। आत्मास्यदीशा किल लोकसाक्षी। नारायणोऽङ्गं नरभूजलायनात् यच्चापि सत्यं न तवैव माया। तच्चेज्जलस्तं तव सज्जगद्वपु किं मे न द्रष्टुं भगवांस्तदैव। किं वा सुदृष्टुं हृदि मे तदैव किं नो सपद्येव पुनर्व्यदर्शी। अत्रैव मायाधमनावतारे ह्यस्य प्रपञ्चस्य बहिस्फुटस्य कृत्स्नस्य चान्तर्जठरे जनन्या माया त्वमेव प्रकृतिं कृतं ते। अस्य कुक्षाविदं सर्वं सात्मं भाति यथा तथा तत्त्वय्यपीह तत्सर्वं किमिदं मायया विना। अद्यैव त्वदृतेस्य किं मम न ते माया त्वमादर्शितम्। एकोऽसि प्रथमं ततो वृजसुहृत् वत्सा समस्ता अपि तावन्तोऽसि चतुर्भुजास्तदखिलै शाकं मयोपाशितास्तावन्त्येव जगत्यभुस्त्वमितं ब्रह्माद्वयं शिष्यते। अजानतां त्वत्पदवीमनात्मनि आत्मात्मना भासि वितत्य मायां सृष्टा विवाहं जगतो विधान इव त्वमेषोऽन्त इव त्रिनेत्र। सुरेश्वरिष्वीश तथैव नृष्वपि तिर्यक्षु यादस्सु अपि ते जनस्य जन्मासतां दुर्मदनिग्रहाय प्रभो विधाता सदनुग्रहाय च। को वेति भूमन् भगवन् परात्मन् योगेश्वरोतिर्भवतस्त्रिलोक्यां क्वा वा कथं वा कति वा कदेति विस्तारयन् क्रीडसि योगमायाम्। तस्माद् इदं जगत् अशेष असत्स्वरूपं स्वप्नाभम् अष्टदिशनं पुरुदुःखदुःखं त्वय्येव नित्यशुभबोधतनावनन्ते मायात उद्यदपि यत् सदैवावभाति। एकस्त्वमात्मा पुरुषः पुराण सत्यः स्वयं ज्योतिरनन्त आद्य नित्योऽक्षरोजस्रसुखो निराञ्जन पूर्णाद्वयो मुक्त उपादितोऽमृत। एवं विदं त्वां सकलात्मनामपि स्वात्मानम् आत्मतयामस्विचक्षते गुर्वर्कलब्धोपनिषत्सु चक्षुष ये ते तरन्तीव भवामृताम्बुधिम्। आत्मानाम् एवात्मतया विजानतां तेनैव जातं निखिलं प्रपञ्चितम्। ज्ञानेन भूयोऽपि च तत्प्रलीयते रज्ज्वामहेर्भोगभवाभवौ यत्। अज्ञानसंज्ञौ भवबन्धमोक्षौ द्वौ नाम नान्यौ स्त्रऋतज्ञभावात् अजस्रसित्यात्मनि केवले परे विचार्यमाणे तरणौ विवाहनी। त्वाम् आत्मानं परं मत्वा परम् आत्मानमेव च आत्मा पुनर्बहिर्मृग्य अहो ज्ञाजनतान्यता। अन्तर्भवेनन्तभवन्तमेव ह्येतत्यजन्तो मृगयन्ति सन्त असन्तमप्राप्य तृप्यन्त्यहिमन्तरेण सन्तं गुणं तं किमु यन्ति सन्त। अतापि ते देवपदाम्बुजद्वय प्रसादलेसानुगृहीत एव हि जानाति तत्त्वं भगवन्महिम्नो न चान्य एकोऽपि चिरन्विचिन्वन्। तदस्तु मे नाथ स भूरिभागो भवेत्र वान्यत्र वा निरश्चां येनाहमेकोऽपि भवज्जनानां भूत्वा निषेवे तव पादपल्लवम्। अहोति धन्या व्रजघोरमन्य स्तन्यामृतं पीतमतीव ते मुदा यासां विभो वत्सतरात्मनात्मनां यत्तृप्तयेऽद्यापि न चालमध्वर। अहो भाग्यम् अहो भाग्यं नन्दगोपव्रजौकसां यन्मित्रं परमानन्दं पूर्णं ब्रह्म सनातनम्। ईशा तु भाग्यमहिमाच्युत तावदस्ताम् एकादशैव हि वयं बत भूरिभाग। एतदृशीकचषकै असकृत्पिबाम सर्वादयोऽङ्घ्रि उदज मध्वमृतासवं ते। तद्भूरिभाग्यमिह जन्म किमप्यतव्यां यद्गोकुलेऽपि कथमाङ्घ्रिरजोऽभिषेकम्। यज्जीवितं तु निखिलं भगवान् मुकुन्द त्वद्यापि यत्पदरजश्रुतिमृग्यमेव। एषां घोषनिवासीनां युत भवान् किं देवरातेति नश्चेतो विश्वफलात् फलं त्वदपरं कुत्राप्ययं मुह्यति। तद्वेषादिव पूतनापि सकुला त्वामेव देवापिता यद्धामामृतसुहृत् प्रियात्मतनया प्राणाशयास्त्वत्कृते। तावत् रागादयस्तेनास्तावत् कारगृहं गृहं तावन्महोऽङ्घ्रिनिगदो यावत् कृष्णनते जना। प्रपञ्चं निष्प्रपञ्चोऽपि विदम्भयसि भूतले प्रपन्नजनतानन्द सन्दोहं प्रतितं प्रभो। जानन्त एव जानन्तो किं बहुक्त्या न मे प्रभो। मनसो वपुषो वाचो वैभवं तव गोचर। अनुजानीहि मां कृष्ण सर्वं त्वं वेत्सि सर्वदृक्। त्वमेव जगतां नाथो जग एतत्तवार्पितम्। श्रीकृष्णवृष्णिकुलपुष्करजोषदायिन् क्षमानिर्जरद्विजपशूदधि वृद्धिकारिन् उद्धर्मसार्वरहर क्षितिराक्षसदृग् आकल्पमार्कमर्हं भगवन् नमस्ते। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे।